दृष्टि परिमित चणक एक हस्ते ददा किम ददा चणक बीज चणक एक पुष्टि परिमित ददा गच्छति एक शिष्य चिंतयति ओ एषः मम गुरुः गुरुः गुरु ब्रह्मा गुरु विष्णु गुरु देव महेश्वर अस्तु अहम किं करिष्यामि सः किं करोति चणकः पूजा कुर्वन्नस्ति किल तत्र गत्वा पेटिकायां कुत्र पेटिकायां किं करोति पेटिकायां स्थापयति चणकः स्थापयति अन्य एक शिक्षक अस्ति सः किं करोति सः चिन्तयति अहं पेटिकायां स्थापयामि चेत् सम्यक् नास्ति सः आश्रमस्य पुरतः गच्छति तत्र बृहत् क्षेत्रः अस्ति सम्यक् क्षेत्रः अस्ति सः किं करोति एक एक चणकः स्वीकरोति भूम्यां स्थापयति कुत्र स्थापयति भूम्यां स्थापयति अनन्तरं सम्यक् जलम् एतत् सर्वं ददाति षण्मासानन्तरं गुरुः आगच्छति द्वौ शिष्यौ तत्र तरुणो रूपसम्पन्नो महत्वं गच्छति जी गुरु आगच्छति सर्वस्य सर्वं सर्व सम्यक् अहं चिन्तयामि चणकम् एक मुष्टिपरिमितं दत्तवान् किं कृतवान् भवान् एक वदति जी वदः हस्तेन स्वीकृतवान् हस्तेन स्वीकृतवान् कुतः स्वीकृतवान् गुरुः हस्ते अस्ति चेत् प्रसादम् अहम् एक पेटिकायां स्थापितवान् प्रतिदिनं पूजा करोमि गुरुः आगच्छति अस्तु अहं पश्यामि सः किं पश्यति पेटिकातः कुतः कीटकाः आगच्छन्ति पिप्पलिकाः आगच्छन्ति सः उद्घाटयति किं नष्टं किमपि नास्ति किमपि अस्ति वा नास्ति किमपि नास्ति सर्वं नष्टम् अन्यशिष्यः सः पृच्छति जी भवान् किं कृतवान् गुरुजी आगच्छतु सः नयति कुत्र नयति पृष्ठभागे क्षेत्रः अस्ति तत्र दर्शयति प्रथमं बीजमस्ति सस्य आगच्छति अनन्तरं वृक्ष भवति अनन्तरं फलानि फलं फले फलानि सो चिन्तयति अहं तु यत् पुष्टिपरिमित दत्तवान् इदानीं तु एकः स्यूतः स्यूतः द्वयं द्वयं बहवः अस्ति सो गुरुः हस्ते श्रीकृष्णजी यत् पाठितवान् सः किं कृतवान् दशदिने संस्कृतपठनं शक्यमस्ति वा तादृशः एक पुष्टिपरिमितः चणकः भवतः हस्ते दत्तवान् भवन्तः किं करोति पेटिकायां स्थापयति वा किं कुत्र स्थापयति वर्धनं भवेत् भाषायाः वर्धनं भवेत् प्रतिदिनं पठामः एतत् मम विनन्तिः अस्ति अस्तु अपेक्षा अपि अस्ति धन्यवादः